ॐ दुर्गादेवे नमः दुर्गाष्टकस्तोत्र कत्यायनी महामाये खड्गबाणधनुर्धरे खड्गधारिणी चण्डी दुर्गादेवी नमोस्तु ते वसुदेवसुते काली वासुदेवसहोदरी वसुन्धराश्रिये नन्दे दुर्गादेवी नमोस्तु ते योगनेत्रे महानेत्रे योगमायी महेश्वरी योगसिद्धिकरी शुद्धे दुर्गादेवी नमोऽस्तु ते शङ्खचक्रगदापाणि शाकजायत बाहवे पीताम्बरधरे धन्ये दुर्गादेवी नमोऽस्तु ते ऋग्यजुस्सामथर्वाण चतुस्सामन्तलोकिनी ब्रह्मस्वरूपिणी ब्रह्मी दुर्गादेवी नमस्तुते वृष्णीणां विष्णुनाथ सहोदरी वृष्णिरूपधरे धन्ये दुर्गादेवी नमस्तु ते सर्वज्ञे सर्वगे सर्वे सर्वेशे सर्वसाक्षिणी सर्वामृतजटाभारी दुर्गादेवी नमस्तु ते महासत्वे अष्टमी नवमी प्रिये अष्टहस प्रिये भद्रे दुर्गादेवी नमस्तु ते दुर्गाष्टकमिदं पुण्यं भक्तितोय पठे नरः सर्वकामवाप्नोति दुर्गालोकं स गच्छति